ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वरप्रकरणे समासस्वरप्रकरणं पठन्तः स्मः। समासस्वरप्रकरणस्यास्य अस्माकं क्रमे तत्र 18 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे विगतपाठे आरब्धस्य चेलखेटकटुककाण्डङ्ग्रहायाम् इत्येतस्य पाठस्य तत्र अन्यानि उदाहरणानि अपि दृष्टवन्तः। प्रजाकाण्डं काण्डशब्दे परतः, ततः उक्तं चेलादिसादृश्येन पुत्रादीनां गर्हा व्याघ्रादित्वात् समासः गर्हायां किं परमचेलम् इति तत्र प्रत्युदाहरणमपि अवलोकितम्। ततः तत्र अग्रिमं सूत्रं पठितं चीरमुपमानम् इति। तत्र उपमानवाची चीरशब्दः उत्तरपदमाद्युदात्तः स्यात् तत्पुरुषे इति सूत्रस्य अर्थः दृष्टः। वस्त्रं चीरमिव, वस्त्रचीरं कम्बलचीरम् इति उदाहरणद्वयं पठितं। ततः उपमानं किं परमचीरम्, अत्र उपमानवाचकता चीरशब्दस्य नास्ति। ततः अग्रे सूत्रं पठितं पललसूपशाकं मिश्रे इति। तत्र पललादीन्युत्तरपदानि आद्युदात्तानि स्युः मिश्रे तत्पुरुषे इति सूत्रस्य अर्थः दृष्टः। घृतपललं घृतसूपः घृतशाकम् इति इमानि उदाहरणानि दृष्टानि। भक्षेण मिश्रीकरणम् इत्यनेन समासः भवति इति मूले एव उक्तं। मिश्रे किं परमपललम् इति प्रत्युदाहरणञ्च दृष्टं। ततः कूलसूदस्थलकर्षाः संज्ञायाम् इति तत्र उदाहरणान्तरम् अस्माभिः दृष्टम्। आद्युदात्तात् तत्पुरुषे इति उक्तं। वस्तुतः सूत्रस्य अर्थस्तु तत्र नाम कूलादीनि यानि शब्दस्वरूपाणि उत्तरपदभूतानि तानि उदात्तानि भवन्ति संज्ञायां गम्यमानायां। दाक्षिकूलं शाण्डिसूदं दाण्डायनस्थलं दाक्षिकर्षः ग्रामसंज्ञाः एताः इति च तत्र दृष्टं। ततः संज्ञायां किं परमकूलं, तदनन्तरं कर्मधारये राज्यम् इति अग्रिमं सूत्रं पठितं। कर्मधारयवर्जिते तत्पुरुषे राज्यम् उत्तरपदम् आद्युदात्तम् इति तत्र सूत्रस्य अर्थः दृष्टः। ब्राह्मणराज्यं, ततः अकेति किं परमराज्यं। तदनन्तरं वार्तिकं पठितं चेलराज्यादिस्वरात् अव्ययस्वरः पूर्वविप्रतिषेधेन इति। तत्र पूर्वविप्रतिषेधेन अव्ययस्वरः एव भवति तत्पुरुषे तृतीयादिसूत्रद्वारा। कुचेलं कुराज्यम् इति अव्ययस्वर एव प्रकृते भवति इति तत्र विचारितं। वार्तिकस्य अर्थः अपि दृष्टः। ततः सूत्रं पठितं वर्ग्यादयश्च, वर्ग्यादीनि उत्तरपदानि आद्युदात्तानि स्युः। सम्यक्। ततः तत्र उक्तं यत् कर्मधारये तत्पुरुषे ये दिगादिषु वर्गादयः पठ्यन्ते त एव इह यत् प्रत्ययान्ताः वर्ग्यादयः गृह्यन्ते इत्युक्तम्। अतएव तत्र मूले उक्तं यत् वर्गादिः दिगाद्यन्तर्गणः। तदनन्तरं सूत्रं पठितम् अस्माभिः पुत्रः पुंभ्यः इति। पुंशब्देभ्यः परः पुत्रशब्दः आद्युदात्तः तत्पुरुषे
दाशकीपुत्रः माहिषपुत्रः। एतदुदाहरणद्वयं पठितं। ततः पुत्रः किं कौटनिमातुलः इति प्रत्युदाहरणं चापि दृष्टं। पुंभिः किं दाक्षीपुत्रः इति प्रत्युदाहरणान्तरं च विचारितं। ततः नाचार्यराजर्त्विक्संयुक्तज्ञात्याख्येभ्यः इति अग्रिमं सूत्रं पठितम्। एभ्यः पुत्रः नाद्युदात्तः इति सूत्रस्य अर्थः दृष्टः। आख्याग्रहणात् पर्यायाणां तद्विशेषाणां च ग्रहणं भवति इत्युक्तं मूले एव। अतः क्रमशः तत्र आचार्यपुत्रः, उपाध्यायपुत्रः, शाकटायनपुत्रः, राजपुत्रः, ईश्वरपुत्रः, नन्दपुत्रः, ऋत्विक्पुत्रः, याजकपुत्रः, होतुः पुत्रः, अत्र षष्ठ्यः अलुक् च दृष्टः, संयुक्ताः सम्बन्धिनः। ततश्च संयुक्तत्वेन सम्बन्धिनः अत्र लक्ष्यन्ते। ततः श्यालपुत्रः, ज्ञातयः मातृपितृसम्बन्धेन बान्धवः, अतः ज्ञातिपुत्रः, भ्रातुष्पुत्रः इति इमानि उदाहरणानि अत्र दृष्टानि। ततः चूर्णादीन्यप्राणिषष्ठ्याः इति अग्रिमं सूत्रं पठितं। प्राणिभिन्नषष्ठ्यन्तात् पराण्याद्युदात्तानि तत्पुरुषे इति सूत्रस्य अर्थः दृष्टः। मुद्गचूर्णम् इति उदाहरणं दृष्टं। ततः अप्रेति किं मत्स्यचूर्णम् इति प्रत्युदाहरणं च दृष्टं। ततः अग्रिमं सूत्रं पठितं। षट्चकाण्डादीनि इति। तत्र अप्राणिभ्यः परा या षष्ठी तदन्तात् पराणि षट्काण्डादीनि आद्युदात्तानि स्युः इति। गतसूत्रेषु काण्डशब्दादारभ्य चेलकेटकटुककाण्डगर्हायाम् इत्यत्र काण्डशब्दादारभ्य षट् यानि शब्दस्वरूपाणि तानि तदेव अप्राणिषष्ठ्याः आद्युदात्तानि इति मूले लाघवेन सूत्रार्थः उक्तः। ततः दर्भकाण्डं, दर्थचीरं, तिलपललं, मुद्गसूपः, मूलकशाकं, नदीकूलम् एवं खलु। इमानि उदाहरणानि दृष्टानि। ततः षट् किं राजसूदः, अप्रेति किं दत्तकाण्डम् एतत् प्रत्युदाहरणद्वयं च तत्र दृष्टं। ततः अग्रिमं सूत्रं पठितं। कुण्डं वनं, कुण्डम् आद्युदात्तं वनवाचिनि तत्पुरुषे। दर्भकुण्डं, कुण्डशब्दः अत्र सादृश्ये, वने किं मृतकुण्डम् इति प्रत्युदाहरणं च तत्र विचारितं। तदनन्तरं सूत्रं पठितं। प्रवृत्त्या भगालम् इति। तत्र भगालवाच्युत्तरपदं तत्पुरुषे प्रवृत्त्या स्यात् अथवा भवति इति शेषः तत्र द्रष्टव्यः। ततः कुम्भीभगालं, कुम्भीनदालं, कुम्भीकपालं मध्योदात्ताः एते प्रकृत्या इत्यधिकृतम् अन्तः इति यावत् इति अधिकारः यत्र सूचितः प्रकृत्या इत्येतस्य। ततः अग्रे सूत्रम् अस्माभिः पठितं पठ्यमानं च वर्तते। शितेर्नित्या बहुवच बहुव्रीहावभसतु इति सूत्रस्य अर्थः गते पाठे अस्माभिः पठितः। तत्र शितेः परं नित्य अबह्वच्कं प्रकृत्या स्यात् अथवा भवति इति। तत्र सूत्रार्थमात्रम् अस्माभिः गते पाठे दृष्टम्। अस्य उदाहरणानि अत्र प्रत्युदाहरणानि अथवा कुतः अयं योगः नाम सूत्रमारब्धं वर्तते इत्येते तु सर्वेपि विषयाः सन्ति विचारणीयाः। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। तत्र अप्रेति किमिति, अप्राणिषष्ठ्या इति किमर्थमित्यर्थः, मृतकुण्डमिति मृद्भाजनविशेष इत्यर्थः, प्रकृत्या भगालम् इति
भगालमित्यर्थग्रहण अर्थग्रहणं तदाह भगालवाचीति। ततः ततः उक्तवान् अत्र व्याख्यानमेव शरणं मध्योदात्ता एते इति लघावन्ते द्वयोश्चेति सूत्रात् शितेः परं नित्याभवच्कं नाम अबह्वच्कं भसत् शब्दवर्जितं बहुव्रीहौ प्रकृतिस्वरं स्यात् इति सूत्रस्य अर्थः व्याख्यायामपि अस्माभिः दृष्टः। इमाः च व्याख्यापङ्क्तयः अथवा एतावत् पर्यन्तं व्याख्याभागं वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे समासस्वरप्रकरणस्य तत्र 18 पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे समासस्वरप्रकरणस्य 19 पाठः तत्र आरब्धः भवति। तत्र शितेर्नित्यादिसूत्रस्य अधुना अग्रे उदाहरणं द्रष्टव्यम्। शितिपादः इत्यस्ति। सूत्रार्थः स्पष्टः अस्ति। नाम शितिशब्दः पूर्वपदत्वेन अपेक्षितः, पादशब्दः उत्तरपदत्वेन अपेक्षितः, स च नित्यम् अबह्वच्कत्वं भजेत। नाम तत्र बहवः अचः न स्युः। पादशब्दः तादृशः एव अस्ति, तत्र द्वौ एव अचः भवतः। तत्र प्रकृत्या नाम प्रकृतिस्वरः भवति इति भावः। सम्यक्। तत्र मूले अग्रिम उदाहरणानन्तरं पङ्क्तिः दृश्यते खलु का पादशब्दो वृषादित्वादाद्युदात्तः इति। पादशब्दः यः वर्तते सः वृषादिगणे पठितः। वृषादीनाञ्च षष्ठाध्यायस्य प्रथमपादस्य 3उत्तरशततमं सूत्रं भवति। पूर्वं पठितमस्ति अस्माभिः। आद्युदात्तः भवति। अतः अत्र पकारात् परतः यः आकारः इति इत्यत्र तस्य आकारस्य सः नाम उदात्तः सः भवति। अपि च प्रकृते नाम प्रकृत्या तिष्ठति। उत्तरपदप्रकृतिस्वरः अत्र भवति। ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः भवति। अपि च तत्र उदात्तादनुदात्तस्य स्वरितः इत्यत्र द इत्यत्र विद्यमानः यः अकारः वर्तते सः स्वरितः च भवति। सम्यक्। तत्र वस्तुतः शिति इति शब्दः तु वर्णानां तणतिनितान्तानाम् इत्यनेन सूत्रेण आद्युदात्ततां भजते। यद्यपि पूर्वपदप्रकृतिस्वरः अत्र प्राप्तः, परन्तु तं प्रबाध्य अत्र उत्तरपदप्रकृतिस्वरः भवति इति वक्ष्यते। अग्रे मूले स्वयमपि वदिष्यति ग्रन्थकारः। उदाहरणान्तरं कथयति। शित्यंसः तत्र मूले कथयति अंशशब्दः प्रत्ययस्य नित्वात् इति। नाम व्याख्याता तत्र कथयति अमेः सन् अंसः। धातोः सन् इति प्रत्ययः अंस इति भवति। अंसः इति प्रयोगः साध्यते। तर्हि नित्यादिर्नित्यम् इत्यनेन आद्युदात्तता तत्र अंस इति एतस्य शब्दस्य भवति इति भावः। तर्हि तदेव शितिः अंसः यस्य इति बहुव्रीहेः प्रसङ्गः भवति। सम्यक्। प्रकृते अंस इति शब्दः आद्युदात्तः इति अस्माभिः ज्ञातमेव। अतः शितेर्नित्या बह्वच बहुव्रीहा भसत् इत्यनेन सूत्रेण अंस इत्येतस्य यः तत्र आदिः उदात्तः सः प्रकृतिभावत्वं प्राप्नोति। ततः अनुदात्तं पदमेकवर्जमिति शेषनिघातः, अपि च उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं च यथा यथमत्र ज्ञेयम् इति। ततः प्रत्युदाहरणं कथयति। शितेः किं दर्शनीयपादः इति। अत्र यद्यपि परतः पादशब्दः द्व्यच्चकः वर्तते, समीचीनं,
तथापि प्रकृते नाम शितिशब्दात् परतः अयं द्व्यच्कः पाद इति शब्दः नास्ति इति कृत्वा उत्तरपदप्रकृतिस्वरः अत्र न भवति। तदेव व्याख्याता कथयति बहुव्रीहौ प्रकृत्या इति पूर्वपदप्रकृतिस्वरः नाम बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यनेन पूर्वपदप्रकृतिस्वरः एव प्रकृते भवति। सम्यक्। तत्र उपोत्तमं रीति इत्यनेन उपोत्तमस्य दर्शनीय इत्यत्र विद्यमानस्य नकारात् परतः स्थितस्य इ इत्येतस्य उदात्तता भवति। सः प्रकृत्या तिष्ठति। अपि च ततः शेषनिघातः अनुदात्तं पदमेकवर्जं ततः तत्र उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं स्वरितात् संहितायाम् अनुदात्तानाम् इति एकश्रुतिः अपि अत्र अवगन्तव्या। व्याख्याता कथयति दर्शनीयशब्दो नियरप्रत्ययान्तः उपोत्तमं रीति इति उपोत्तमोदात्तः इति अयं च विषयः अस्माभिः उक्तः एव। अग्रे कथयति अभसत् किं शितिभसत् इति नाम भसत् शब्दः परतः न भवेत् एवं खलु इत्यस्ति विशेषः। अतः प्रकृते नाम शितिशब्दात् परतः भसत् शब्दः अत्र बहुव्रीहौ शितिः भसत् यस्य अथवा कथञ्चित् बहुव्रीहि अर्थः अत्र द्रष्टव्यः। भसति इति यः शब्दः सः द्व्यच्कः एव अस्ति। नाम अबह्वच्कत्वं तस्य वर्तते अथवा अबह्वच्कं तद् वर्तते। द्वौ एव अचौ तत्र भवतः। तथापि प्रकृते उत्तरपदप्रकृतिस्वरः न भवति अभसत् इति निषेधकारणात्। शितिराद्युदात्तः व्याख्याता कथयति शितिराद्युदात्त इति वर्णानां तणति नितान्तानाम् इति सूत्रेण। अतः प्रकृते शिति इत्यत्र आदिरुदात्तता एव भवति। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यनेन शकारात् परतः विद्यमानः उदात्तः प्रकृत्या तिष्ठति। ततः अनुदात्तं पदमेकवर्जम् इति शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इति स्वरितत्वं किञ्च तत्र स्वरितात् संहितायाम् अनुदात्तानाम् इति एकश्रुतिः च तत्र भवति। सम्यक्। ततः अग्रिमं सूत्रम् अधुना पठनीयं वर्तते। गतसूत्रे एतावानेव विशेषः भवति। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। गतिका मूले पश्यामश्चेत् सूत्रं भवति गतिकारकोपपदात् कृत् इति। अत्र सूत्रे द्वे पदे भवतः गतिकारकोपपदात् इति तत्र पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। कृत् इति प्रथमा विभक्तेः एकवचनान्तं पदं भवति। सम्यक्। तत्र तत्पुरुषे शालायां नपुंसके इत्यतः तत्पुरुषे इत्यनुवर्तते। उत्तरपदादिः इत्यतः उत्तरपदम् इति विभक्ति विपरिणामेन आनेयम्। अपि च प्रकृत्या भगालम् इत्यतः प्रकृत्या इति च अनुवर्तते। समीचीनं। तत्र व्याख्याता कथयति शितेर्नित्या बह्वच। व्याख्यातुः अपि पूर्वम् एकवारं विग्रहं पश्यामः। गतिकारकोपपदात् इति समस्तपदं किल वर्तते। अतः गतिश्च कारकञ्च उत्तरपदञ्च एतेषां समाहारद्वन्द्वः प्रकृते वर्तते। गतिकारकोपपदं तस्मात् गतिकारकोपपदात् इत्येवम् अत्र विग्रहः ज्ञेयः। समीचीनं। ततः अग्रे कथयति शितेर्नित्या बह्वच इत्यतः व्याख्यातारम् अधुना पश्यामः। शितेर्नित्या बह्वच इत्यतः बहुव्रीहिग्रहणं नानुवर्तते। कुतः अस्वरितत्वात् एवं खलु तस्य अनुवर्तनमत्र नास्ति।
यतः तत्र बहुव्रीहिग्रहणं कृतं खलु शितेर्नित्या बहुवच बहुव्रीहा वसत् इति। सः अस्वरितः वर्तते। यद्यपि स्वरचिह्नानि अस्मिन् काले सूत्रेषु न दृश्यन्ते, परन्तु सः उच्चारणगतोऽपि कश्चन विषयः भवति स्म। पूर्वं लेखनपरिपाट्यामपि आसीत् इति तदा तदा अस्माभिः स्वरितेनाधिकारः इत्यादि चर्चासमये विस्तरेण विचारितमेव भवतु। ततः कथयति किन्तु तत्पुरुषे शालायां नपुंसके इत्यतः व्यवहितमपि तत्पुरुषग्रहणम् अनुवर्तते। तत्तु अनुवर्तते व्याख्यानात् तत्र स्वरितत्वात् वा तदाह तत्पुरुषे इति। सम्यक् सूत्रार्थः द्रष्टव्यः। एभ्यः केभ्यः नाम गतिकारकोपपदेभ्यः, नाम गतिसंज्ञकात् कारकात् कस्माच्चित् उपपदाच्च कस्माच्चित्। सम्यक् एभ्यः कृदन्तं प्रकृतिस्वरं स्यात् तत्पुरुषे, नाम एभ्यः परतः कृदन्तं यत् पदं वर्तते। कृतिति प्रत्ययस्य खलु विशेषणम्, अतः प्रत्ययग्रहणे तदन्ताः गृह्यन्ते इति च वयं जानीमः। सम्यक् एभ्यः कृदन्तं प्रकृतिस्वरं स्यात् तत्पुरुषे, नाम तत्पुरुषसमासे इति भावः। समीचीनम्। अत्र सूत्रे अस्माभिः विशिष्टाः विचाराः, व्याख्यागतसिद्धान्ताः च मूलसिद्धान्ताः च व्याख्यामाश्रित्य पठनीयाः वर्तन्ते विस्तरेण। अतः सर्वोऽपि विषयः अत्र सावधानतया अस्माभिः अवगन्तव्यः, अवधारणीयः। तत्र प्रथमम् उदाहरणम् उपस्थाप्यते। प्रकारकः। प्रकारक इति व्याख्यातः कथयति कुगति इति समासः। कुगतिप्रादयः इति पूर्वं पठितं खलु। प्रगतः आकारः, प्रगतः आचार्यः, प्राचार्यः, प्रगतः आकारः। तत्र प्रकारः प्रकारकः इति अस्ति। प्र इत्यनेन प्रगतं कारकं प्रकारकम् एवं। प्रगतः कारकः प्रकारकः पुल्लिङ्गे अपि भवितुमर्हत्येव खलु। कथयति कुगति इति समासः, नाम तत्पुरुष भेदविशेषः एव भवति कुगतिप्रादयः इति। लित्स्वरेण पूर्वप्रत्ययादुदात्तम् इति भवति खलु। नाम प्रकृते कृद् इति एतस्मात् धातोः णुल् त्रिचौ इत्यनेन णुल् इति प्रत्ययः क्रियते खलु। अतः लिति इत्यनेन पूर्वप्रत्ययादुदात्तम् एवं खलु। आद्युदात्तता अस्य भवति। तर्हि सूत्रेण किमुक्तम्? एभ्यः कृदन्तं प्रकृतिस्वरं स्यात् तत्पुरुषे। तर्हि एभ्यः नाम एते गत्यादयः ये अत्र परिगणिताः सन्ति, ते अत्र के सन्ति? तेषु अत्र प्र इति अस्ति गतिसंज्ञकः। अतः तस्मात् परतः ककारात्, तस्मात् परतः कारक इति कृदन्ततां भजते। कृत् अर्थात् कृदन्तं तद्वर्तते। कृदन्तमिति कृत् इत्यतः अर्थः लब्धः इति वयं जानीमः। अतः कारक इत्यत्र ककारात् परतः विद्यमानः यः आकारः, सः तत्र उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः। ततश्च उदात्तादनुदात्तस्य स्वरितः इति तत्र स्वरितविधानम्, अपि च स्वरितात् संहितायाम् अनुदात्तानाम् इति एकश्रुतिः च अत्र अवगन्तव्या। सम्यक् उदाहरणान्तरं प्रस्तौति। तत्र प्रहरणम् इत्यस्ति। अत्रापि गतिसंज्ञकं प्र इति पूर्वपदं वर्तते। हरणम् इति ल्युडन्तम् उत्तरपदं वर्तते। हृधातोः ल्युट् प्रत्यये सति हरणम् इति सिद्ध्यति। अत्रापि लिटि इत्यनेन आद्युदात्तता सम्पद्यते। अतः हकारात् परतः विद्यमानः अकारः अत्र प्रकृत्या तिष्ठति प्रकृतसूत्रेण। ततः अनुदात्तं पदमेकवर्जमिति शेषनिघातः। उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं। स्वरितात् संहितायाम् अनुदात्तानाम् इति एकश्रुतिः च अत्र द्रष्टव्या। सम्यक् उदाहरणान्तरं प्रस्तौति। शोणाधृष्णु नृवाहसा इति। अत्र
नृवाहसा इति एतस्मिन् पदे अस्ति चर्चा। अत्र व्याख्याता कथयति नृन् वहतीति विग्रहः, एवं खलु। ततश्च तत्र वहिहाधाञ्भ्यश्छन्दसि इत्यनेन सूत्रेण असुन् इति प्रत्ययः भवति। तद् व्याख्याता कथयति वसेर्णित् इत्यतः वसेः इति कर्तव्यं तत्र, एवं खलु। वसेर्णित् इत्यतो णिदित्यनो वृत्तेः असुनो णित्वात् उपधा वृद्धिः। तर्हि तत्र नृ वह असुन् उपधा वृद्धिः, नृवाह असुन्, नृवाहस् इति शब्दः भवति। तस्य तृतीयाविभक्तेः एकवचनान्तता अत्र वर्तते। सम्यक्। नृवाहस् इति शब्दः सिद्धः भवति। उपपदसमासः अत्र भवति। प्रकृते नाम कर्मरूपम् उपपदं वर्तते। किं विग्रहे अस्माभिः दृष्टं खलु, नृन् वहति इति। अतः नाम तत्र कर्म इति कारकात् परतः कृदन्ततां भजते यावान् भागः अस्मिन् पदे, सः अस्ति वाहस् इति। सम्यक्। अतः वाहस् इति यः शब्दः वर्तते सः प्रकृते प्रकृतिस्वरत्वं प्राप्नोति। तदेव व्याख्याता कथयति नित् स्वरेण उत्तरपदम् आद्युदात्तं। नाम वाहस् इति यः शब्दः वर्तते सः आद्युदात्तभूतः वर्तते। तर्हि वकारात् परतः यः आकारः सः उदात्तः भवति। तदनन्तरं अनुदात्तं पदमेकवर्जम् इति तेन शेषनिघातः भवति। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितत्वं भवति। स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन अत्र एकश्रुतिः च अवगन्तव्या। सम्यक्। इति कारकात् परतः कृदन्तस्य तत्र प्रकृतिस्वरस्य उदाहरणं दृष्टम्, एवं खलु। पूर्वं गतिसंज्ञकात् परतस्य तत्र कृदन्तस्य प्रकृतिस्वरस्य उदाहरणद्वयं दृष्टं, प्रकारकः प्रहरणम्। अधुना कारकात् परतः विद्यमानस्य गतिसंज्ञकस्य एकम् उदाहरणं, नाम गतिसंज्ञकस्य प्रकृतिभावस्य एकमिदम् उदाहरणम् अस्माभिः एतावता दृष्टं वर्तते। उदाहरणान्तरं पश्यामः। तत्र मूले कथयति इद्मप्रव्रश्चन इति, एवं खलु। तत्र व्याख्याता कथयति प्रवृश्च्यते येन इति करणे ल्युट् क्व प्रवृश्चन न प्र इति पूर्वकात् तत्र करणार्थकः ल्युट् भवति। कर्मषष्ठ्यन्तेन इद्मशब्देन समासः, इद्मस्य प्रवृश्चनः। सम्यक्। अत्र गतिप्रयुक्ते कृतस्वरे कृते कारकप्रयुक्तः कृतस्वरः इति। नाम प्रवृश्चन इत्यनयोः अपि कश्चन समासः वर्तते खलु। गतिसंज्ञकात् परतः वृश्चन इति शब्दः वर्तते। वृश्चन इति लित्वात् लिति इत्यनेन आद्युदात्ततां भजते। अतः व्र इत्येतस्मात् परतः विद्यमानः तत्र अकारः उदात्तः भवति, एवं खलु। कथयति गतिस्वरे कृते कारकप्रयुक्तः कृतस्वरः। नाम इदम् इद्मस्य अत्र कर्मणि षष्ठी अस्ति खलु इति उच्यते खलु। अतः इद्म अत्र कारकभूतं वर्तते। तर्हि कारकम् आश्रित्य ततः परतः तत्र प्रवृश्चन इत्यत्र स्वरः प्रकृतिभावत्वं प्राप्नोति। तर्हि द्विः प्रकृतिभावः भवति वा, एवं खलु। इत्येव खलु व्याख्यातुः पङ्क्तेः अभिप्रायः। नाम गतिप्रयुक्ते कृतस्वरे कृते आदौ गतिप्रयुक्तं कृतस्वरः क्रियते। गतिप्रयुक्तः कृतस्वरः क्रियते। तत्र व्र इत्यस्य उदात्तता भवति। ततः शेषनिघातत्वात् सः शब्दः नाम तस्य प्र इत्यत्र विद्यमानः अकारः अनुदात्तः खलु सम्पद्यते, एवं किल। अतः तत्र इद्म एतदनन्तरं प्रकृतिभावः यदा अस्माभिः क्रियते, किम् एभ्यः कृदन्तं प्रकृतिस्वरं
स्यात् तत्पुरुषे। नाम तस्य वस्तुतः शिष्टस्वरः तु तत्र व्र इत्यत्र विद्यमानः अकारः एव, तथापि तत्र ग्राह्यः, अतः स एव तत्र प्रकृतिभावं पुनरपि प्राप्नुयात्। ततः पुनः शेषनिघातः समग्रस्य समस्तपदस्य भवति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन इत्यर्थः। ततः उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं। ततः च स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः च तत्र जायते। सम्यक् इति अयमस्ति अत्र कश्चन विशेषः। सम्यक्। ततः अग्रिमानि उदाहरणानि पश्यामः। कारकात् परतः कृदन्तस्य प्रकृतिस्वरस्य उदाहरणद्वयं दृष्टं। प्रहरणं किमिति नृवाहसा इद्म प्रव्रश्चनः। इदानीम् अग्रे कथयति, मूले कथयति, पश्यन्तु। उपपदात्, नाम इदानीम् उपपदात् परतः कृदन्तस्य प्रकृतिस्वरस्य उदाहरणं कथयामि इति तत्र अस्य ग्रन्थकारस्य उपपदात् इति वचनस्य कथनस्य अभिप्रायः। उच्चैः कारमिति। सम्यक्। मूले एकम् उदाहरणं दत्तं। प्रथमं कथयति, अव्यये अयथाभिप्रेताख्याने क्रियमाणं लौ इति सूत्रं पूर्वं पठितं खलु। कथयति इति णमुल्, नाम अव्यये उपपदे सति उच्चैः, अत्र अव्ययं भवति इति वयं जानीमः। णमुलु एवं खलु। तत्र हि उच्चैः इति उपपदम्, उपपदसमासः वर्तते, उच्चैः इति उपपदं भवति। अतः ततः परतः कारम् इत्येतस्य तत्र नाम कृदन्तत्वं भवति। णमुल् अस्ति, स च लित् अस्ति, अतः लित्वात् आद्युदात्तता तस्य भवति। अतः ककारात् परतः यः आकारः वर्तते सः उदात्तः भवति। ततः उदात्तादनुदात्तस्य नैव अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। उदात्तादनुदात्तस्य स्वरितः इत्यनेन रेफात् परतः विद्यमानः अकारः च स्वरितः भवति। समीचीनम्। अत्र उदाहरणेषु सर्वत्र स्वरः नावलोक्यते इति वयं जानीमः। अतः स्वयं तत्र स्वरविवेकः कर्तव्यः। यदि चिह्नं तत्र चिह्नाङ्कनमपि यदि वयम् इच्छामः तर्हि अग्रे अस्ति ईषत्करः इति। सम्यक्। ईषत्करः इत्येव अस्ति व्याख्यायां। सः ईषत्कार इति कथयति, कार नास्ति खलु। कथयति ईषद्दुःसुषु कृच्छ्राकृच्छ्रार्थेषु खल् इति खल् पूर्वं पठितः वर्तते। अयं विषयः उपपदसमासे नास्ति क्लेशाय। उभयथापि लित्स्वरः, नाम कृत्सु पठितः वर्तते। उभयथापि लित्स्वरः एवं खलु। नाम णमुल् इत्यत्रापि लित्त्वं वर्तते, खल् इत्यत्रापि लित्त्वं वर्तते इति भावः। उभयत्रापि इति वक्तव्यमिति चिन्तयामि। अस्तु, तर्हि लित्वात् आद्युदात्तता भवति। नाम अत्र उपपदं किम् अस्ति, ईषद् इति उपपदं वर्तते। उत्तरपदं कृदन्तभूतं किं वर्तते, कार इति वर्तते। कार इति खल् प्रत्ययद्वारा कथं लभ्यते इति कृत्सु अस्माभिः पठितं वर्तते। खलः अवशिष्यते, गुणादिकं भवति, ईषत्कार इति साध्यते। तर्हि प्रकृते तदेव गतिकारकोपपदात् कृत इत्यनेन ईषदिति उपपदात् परतः कर इत्येतस्य ककारात् परतः विद्यमानस्य अकारस्य प्रकृतिस्वरत्वं भवति। ततः तत्र अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। उदात्तादनुदात्तस्य स्वरितः इत्यनेन च तत्र स्वरितत्वं भवति इति भावः। रेफात् परतः विद्यमानः अकारः स्वरितत्वं प्राप्नोति। समीचीनम् इति इमानि उदाहरणानि सन्ति। उदाहरणेषु स्पष्टता यदि अस्ति तर्हि अग्रिमः विचारः अपि तत्र सुलभतया अवगताः भवन्ति। अधुना प्रत्युदाहरणविचारं कुर्मः। तत्र मूले पृच्छति खलु गतीति किम्, एवं खलु। नाम
गति इत्यनेन सर्वेषामपि ग्रहणं तत्र कर्तव्यं। किं गतिकारकोपपदात् इति कुतः उक्तम् इति भावः। समीचीनं। तत्र कथयति देवस्य कारकः इत्यस्ति। एवं खलु प्रकृते देवस्य इति पूर्वपदं यद् वर्तते तस्य गतिसंज्ञात्वं नास्ति। समीचीनं। तस्य कारकत्वं नास्ति, सम्बन्धः सः। अतः तस्य उपपदत्वं चापि नास्ति। अतः प्रकृते गतिकारकोपपदात् कृदन्तं कारकः इति पदं नास्ति इति कृत्वा उत्तरपदप्रकृतिस्वरः अत्र न भवति इति भावः। कथयति शेषलक्षणा षष्ठी इति मूले उक्तं खलु। शेषलक्षणा षष्ठी, सम्यक्। षष्ठीशेषे इति पठितं खलु। सम्बन्धः कः भवति? शेषद्वारा शेषशब्देन तत्र कारकप्रातिपदिकादिव्यतिरिक्तः अर्थः कश्चन सम्बन्धपरः अवगम्यते, तत्र भवति इति पठितं खलु। तदेव अत्र उच्यमानं वर्तते। कथयति न कर्मलक्षणा षष्ठी एषा नास्ति, परन्तु शेषलक्षणा षष्ठी एषा वर्तते। समीचीनं। ततः कथयति तथा सति कारकमेव देवदत्तः स्यात्। तर्हि तु देवदत्तः कारकमेव स्यात्। त्रिजगाभ्यां कर्तरीति समासप्रतिषेधश्च स्यात्। त्रिजगाभ्यां कर्तरि इत्यनेन समासस्य प्रतिषेधोऽपि स्यात्। एवं खलु इति कृत्वा प्रकृते देवस्य कारकः इत्यादिषु गतिकारकोपपदानाम् अभावात् उत्तरपदप्रकृतिस्वरः नैव शङ्क्यः इति अत्र विचारः क्रियते। यद्यप्यत्र मूले समस्तपदं नोदाहृतं वर्तते, देवदत्तस्य कारकः इति व्यस्तपदमेव उदाहृतं वर्तते इत्यपि अवधेयम्। सम्यक्। इति एतावान् विशेषः अस्मिन् प्रत्युदाहरणे भवति। अधुना प्रकृतसूत्रे कृद्ग्रहणं किमर्थं कृतं वर्तते इति विचारः करिष्यते अथवा क्रियमाणः वर्तते। सामान्येन वयं नाम पुस्तके उक्तं विवरणम् अपि एकत्र संस्थाप्य स्वयं यदि चिन्तयामः तर्हि कृद्ग्रहणं किमर्थं गतिकारकोपपदात् इत्येव कुतः न उच्यते इति चेत् सामान्यतया वयं चिन्तयितुं शक्नुमः। यदि कृद्ग्रहणं न क्रियेत तर्हि गतिकारकोपपदात् परतः कृद्भिन्नः यः कोऽपि यदि भवति, एवं खलु, तस्यापि तत्र उत्तरपदप्रकृतिस्वरत्वं प्राप्येत कृद्भिन्नस्यापि पदस्य। अतः कृद्भिन्नस्य पदस्य उत्तरपदप्रकृतिस्वरत्वं न भवेत्, तदर्थं प्रकृते कृद्ग्रहणं कर्तव्यम्। एवं खलु। नाम कृदन्तात् भिन्नं यत् पदं तत्पदम् उत्तरपदत्वेन यदि भवति तस्य प्रकृतिस्वरता न स्यात्, तदर्थं प्रकृते कृद्ग्रहणं कर्तव्यम् इति। परन्तु एवं विचार्यमाणे किं गतिकारकोपपदात् तादृशं गतिकारकोपपदात् परतः तादृशं पदं यदि लभ्यते वा यत् कृदन्तभिन्नं भवति, नाम तादृशाः समासाः भवितुम् अर्हन्ति किल। अर्हन्ति चेत् तर्हि तत्र उत्तरपदप्रकृतिस्वरता प्राप्ता भवति वा इत्यादिकं सर्वम् इदानीम् अग्रे विचारणीयं वर्तते। सम्यक्। तत्र आदौ तु स्पष्टं कथयति मूले किं कृद्ग्रहणं स्पष्टार्थम् इति। तावत् पर्यन्तं गच्छन् व्याख्याता अत्र कांश्चन विषयान् उपस्थापयन्नस्ति। तान् विषयान् पठामः। तत्र मूले कथयति, पश्यन्तु।
अत्र कृद्ग्रहणं किमर्थम् इति आदौ प्रश्नम् उपस्थापयति। निर्गतः कौशाम्ब्याः निष्कौशाम्बिः इत्यत्र मा भूत्। सम्यक्। निष्कौशाम्बि निर् इत्येतस्मात् निष् इति आयातं खलु षत्वादिकं कृत्वा। तर्हि तत्र निरिति गतिसंज्ञकात् परतः तत्र कौशाम्बि इति शब्दः कृद्भिन्नः यः वर्तते तस्मिन् तत्र उत्तरपदप्रकृतिस्वरता न स्यात् इति तदर्थं कृद्ग्रहणं कर्तव्यम् इति पूर्वपक्षी प्रकृते कथयति। समीचीनम्। ततः अग्रे कथयति नैतदस्ति, नाम इदं प्रयोजनं नास्ति यद्भवता पूर्वपक्षिणा उच्यते। सम्यक्। कुतः नास्ति? बोधनीयं खलु। कथयति यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञाः भवन्ति। सम्यक्। कथयति न च कौशाम्बी शब्दं प्रति क्रियायोगः। सम्यक्। कारकञ्च क्रियायामेव सम्भवति। कारकविषये पुनः चर्चां कुर्मः। प्रकृते निर् इत्येतस्य गतित्वं विग्रहः यः कृतः खलु, निर्गतः कौशाम्ब्याः, तत्र गतः इति गत इति पदे गमनक्रियाया वर्तते, तां क्रियां प्रति एव निर् इत्येतस्य गतिसंज्ञा वर्तते। कौशाम्बी इति पदं प्रति तस्य गतिसंज्ञा नास्ति इति कृत्वा प्रकृते नाम गतिकारकोपदात् कृत् इत्यनेन तत्र कृद्ग्रहणाभावे अपि उत्तरपदप्रकृतिस्वरत्वं न प्राप्नोति इति भावः। सम्यक्। अग्रे कथयति कारकञ्च क्रियायामेव सम्भवति। एवं खलु, कारकमपि क्रियायामेव भवति, तत्र क्रिया काचित् अपेक्षिता भवति। उपपदमपि धात्वधिकारे सप्तमी निर्दिष्टं प्रत्ययनिमित्तम् उच्यते। अतः प्रकृते तत्र प्राप्तिरेव नास्ति इति उच्यमानमस्ति। अग्रे कथयति तदेवं गत्यादिभिरपि क्रियावाच्युत्तरपदमाक्षिप्यते। नाम गतिद्वारा, प्रकृतसूत्रगतिद्वारा, कारकद्वारा, उपपदद्वारा च उत्तरपदं क्रियावाचकत्वं भजेत। प्रकृते कौशाम्बी इति तु उत्तरपदं नास्ति एव खलु, मानव आक्षिप्यते। धातोश्च क्रियावाचित्वं तस्माच्च द्वये प्रत्ययाः कृतस्तिङश्च। धातोः वस्तुतः द्वये प्रत्ययाः अथवा द्वये, सत्यं, बहुवचने अस्ति वा इति, अयच् प्रत्ययान्ततया इदं प्रयुक्तं, नाम द्विविधाः प्रत्ययाः इति भावः। उभये देवमनुष्याः इति कथयामः खलु, तादृशः कश्चन प्रयोगः कृतः इति भाति। द्वये प्रत्ययाः कृतस्तिङश्च, नाम तत्र कृतः अपि च तिङः भवन्ति। कस्मात्? धातोः। तत्र तिङन्तेन समासाभावः। तिङन्तेन तु समासः न भवति, कृदन्तमेव सम्भवति। सम्यक्। अनुव्यचलति इत्यत्र तु न गतित्वनिबन्धनः समासः, किन्तु सुबन्तेन योगविभागात् समासः। एवं खलु। तत् अस्माभिः अव्ययविभक्ति इत्यत्र पठितं। तस्मान्नार्थः कृद्ग्रहणेन, अतः आहत्य प्रकृते कृद्ग्रहणं नापेक्षितमेव इत्युच्यते। इत्यतः अतः कथयति किं कृद्ग्रहणं स्पष्टार्थमिति। आहत्य भोः प्रकृते कृद्ग्रहणं यद् कृतं वर्तते तत् स्पष्टार्थं वर्तते। तद् यदि न क्रियते तर्हि अपि इष्टानि लभ्यन्ते, अनिष्टानि च वारितानि भवन्ति रूपाणि। अतः प्रयोगाः इष्टाः अनिष्टाः सर्वेपि सिद्ध्यन्ति इति भावः। अग्रे कथयति कृद्ग्रहणं स्पष्टार्थम् इति। य एवं प्रतिवक्तुम् असमर्थः तं प्रति विस्पष्टार्थं क्रियते इत्यर्थः। एवं खलु। नाम एवं रीत्या कृद्ग्रहणम् अत्र नापेक्षितं, तद्विनापि प्रकृते रूपाणां सिद्धिः भवति इति प्रतिपादनाय यः पूर्वपक्षी वक्तुं यः असमर्थः वर्तते, यस्य सामर्थ्यं नासीत् एतावन्तं विषयम् अवगन्तुम्, एवं खलु, तं प्रति विस्पष्टार्थं क्रियते। सम्यक्। अतः सः अत्र स्पष्टतार्थं प्राप्नुयात् कृद्ग्रहणं, भ्रान्तः यथा न स्यात्
तादृशः अध्येता अत्र कृतग्रहणेन सरलतया अर्थबोधं कुर्यात् प्राप्नुयात् इति एतदर्थं कृतग्रहणं कृतं वर्तते। तद्विनापि इष्टानि तु सिद्ध्यन्त्येव इति ग्रन्थकर्तुः अभिप्रायः। समीचीनम्। अग्रे केचन विचाराः सन्ति, तानपि पठामः। कथयति, ननु विस्पष्टार्थं क्रियमाणे कृतग्रहणे आमन्तेन प्राप्नोति पचतितरामिति। अस्याः पङ्क्तेः अवगमनम् अथवा इतः परं यद् विश्लेषणम् उक्तं तस्य विश्लेषणस्य अवगमनस्य कृते पचतितराम् इत्येतस्य रूपस्य सिद्धिः ज्ञायेत। सम्यक्। प्रपूर्वकात् पच धातोः तिप् भवति, प्रपचति इति रूपं साध्यते। ततः अतिशायने तिङश्च इत्यनेन तर् प्रत्ययः भवति, पचति तर। सम्यक्। ततः तत्र एकं सूत्रमस्माभिः पूर्वं पठितमासीत्, किमे तिङं व्ययघातां वद्द्रव्यप्रकर्षे इति भवन्तः स्मरेयुः इति अहं चिन्तयामि। किमः एकारान्तात् तिङन्तात् अव्ययेभ्यश्च यः विहितः घः सः किमे तिङं व्ययघः, तस्मात् प्रातिपदिकात् अद्रव्यप्रकर्षे आमु प्रत्ययः भवति। सम्यक्। पचति तमां, पचति तरां, पचति तमाम् इत्यादीनि उदाहरणानि अस्माभिः साधितानि खलु। अतः आम् प्रत्ययान्तस्य प्रकृते पदत्वं भवति, अतः तद्धितान्तत्वं भवति। एवं खलु। यदि वयं प्र इति पृथक् कृत्यापि आमन्तं, नाम आमन्तमादौ साधयेम, पचति तराम् इति आमन्तमादौ साधयेम, तद् सुबन्तम् एव खलु सम्भवति। ततः आमन्तात् पुनः तत्र सुबुत्पत्तिः, ततः तस्य लोपः भवति। एवं खलु। पुनः प्र इत्यनेन समासं यदि कुर्मः, पश्चात् यदि गतिसमासम् अत्र कुर्मः, तर्हि अपि प्रकृते वस्तुतः पचति तराम् इत्येतस्य तु कृदन्तता कथञ्चिदपि नास्ति। यतः आम् इति यः प्रत्ययः वर्तते, आमु यः प्रत्ययः वर्तते, सः तु तद्धितप्रत्ययः भवति। पुनः अत्र ततः अपि पूर्वं, नाम आम् प्रत्ययस्य प्रकृतिः या वर्तते पचति तर इति, तस्यापि तद्धितान्तता एव भवति। पचति इत्येतस्य तिङन्तता भवति। अतः वस्तुतः कृतग्रहणकारणात् प्रकृते नाम तत्र उत्तरपदं प्रकृते कृदन्तभूतं नास्ति इति कृत्वा प्रकृते समासः न प्राप्तः भवति इति। तत्र एषा प्रक्रिया मया एतदर्थं स्मारिता, येन अग्रिमस्य विचारस्य पूर्णतया स्पष्टता स्यात्। सम्यक्। पुनः इदानीं व्याख्यातुः पङ्क्तिम् एकवारं पठामः। सः किं कथयति, ननु विस्पष्टार्थम् इति विस्पष्टार्थमपि क्रियमाणे कृतग्रहणे आमन्तेन प्राप्नोति। नाम तद् विस्पष्टार्थम् अस्तु वा स्पष्टार्थं भवतु वा, आमन्तः पचति तरामिति आमन्तं यत् पदं वर्तते तस्य तु कृदन्तता नास्ति एव इति कृत्वा न प्राप्नोति। किं न प्राप्नोति, उत्तरपदप्रकृतिस्वरत्वं न प्राप्नोति इति कथयति। ततश्च समासस्वरं बाधित्वा समासस्य, नाम समासः अत्र वर्तते इति कृत्वा समासस्तस्य बाधं कृत्वा अव्ययस्वरः एव स्यात्। अतः आह अव्ययस्वरः नाम तत्पुरुषे तुल्यार्थतृतीया सप्तम्यपमाना व्ययदीया कृत्याः इति पूर्वं पठितं खलु। कथयति, तत् आह प्रपचति तराम् इत्यादि। मूले अवलोकनीयं किं, नाम पङ्क्तिः एकवारं पठनीया। प्रपचति तराम् इत्यत्र तरबाद्यन्तेन समासे कृते आम्, तत्र शिष्टस्वरात् आम् स्वरः भवति इत्येके। एवं खलु। आम् स्वरः एव तत्र शिष्टत्वात् भवति इति। आम् इति प्रत्ययः वर्तते खलु। प्रत्ययः परश्च आद्युदात्तश्च उदात्तता सह भवति, ततः शेषनिघातः, उदात्तः सह भवति, ततः शेषनिघातः भवति इति एके इति केचन विद्वांसः कथयन्ति। अपरः अपि अत्र पक्षः अस्ति, तं पक्षं पश्चात् पश्यामः। ततः पूर्वं व्याख्याता किं कथयन्नस्ति इति पश्यामः। कथयति, इत्येक इत्यस्य, नाम इत्येके इत्यस्य कृतग्रहणं विस्पष्टार्थम् इत्यादिना कृत्सनेन सम्बन्धः, नाम कृत्सनेन वाक्येन सम्बन्धः अत्र वर्तते इति भावः। समीचीनं। तदयम् अर्थः
कृतग्रहणं विस्पष्टार्थम् आमन्ते दोषाभावः इति केचिदाचार्याः व्याचक्षते इति भावः। सम्यक्। नाम कोऽपि दोषः नास्ति इति भावः। सम्यक्। अग्रे कथयति पचति देश्यार्थं त्विति। मूले पङ्क्तिः द्रष्टव्या। किं कथयति नाम तत्र सति किमुक्तं पचति देश्यार्थं तु कृतग्रहणम् इत्यन्ये। नाम पचति देश्यार्थं तत्र कृतग्रहणस्य अपेक्षा अस्ति। एतं विषयम् अहं सामान्येन आदौ कथयामि, ततः व्याख्यायां वयं प्रविशामः। नाम अन्ये तु केचन तत्र पचति देश्यार्थं तत्र नाम पचति इति प्रपचति इत्येतस्मात् यदि तत्र देशीयर् इति प्रत्ययः कल्पप् इति च प्रत्ययः यदि क्रियेत तदा तत्र कृतग्रहणस्य अपेक्षा भवति इति उच्यते। देशीय कल्प इति अनयोः द्वयोः कृत्वं वर्तते खलु, कृतसंज्ञा वर्तते खलु। अतः क्षन्तव्य कृतना तद्धितप्रत्ययाः तद्धितान्ताः एते वर्तन्ते खलु। अतः कृतग्रहणस्य अपेक्षा वर्तते। नाम तद्धितान्तानामपि तत्र नाम तत्र उत्तरपदप्रकृतिस्वरता यथा न स्यात् तदर्थं कृतग्रहणम् अपेक्षितम् इति उच्यते। अन्यथा कृतभिन्नस्यापि तत्र उत्तरपदप्रकृतिस्वरता स्यात् इति अन्ये केचन आचार्याः कथयन्ति इति उच्यमानमस्ति। अस्तु, इदानीं तत्र व्याख्यातारं पश्यामः किं सः कथयन्नस्ति। कथयति आदिशब्देन प्रपचति कल्पं प्रपचति देशीयः। प्रपचति आदिशब्दः को प्रयुक्तः प्रपचति देश्यार्थं तु कृतग्रहणम् इत्यन्ये। आदिशब्दः मूले न दृश्यते खलु, प्रपचति देश्यार्थम् इत्येव दृश्यते खलु पाठः। अतः आदिग्रहणं क्व कृतम् इति द्रष्टव्यम्। अस्तु, पठामः व्याख्यातारं। कदाचित् व्याख्यातुः पाठे प्रपचति देश्याद्यर्थमिति किमपि स्यात् वा पाठः द्रष्टव्यं, विचारणीयं। यतः अहं मूले आदिशब्दं न पश्यन्नस्मि। प्रपचति देश्यार्थम् इति पङ्क्तौ। अस्तु, आदिशब्देन प्रपचति कल्पं प्रपचति देशीयः प्रपचति रूपम् इत्येतेषां त्रयाणां ग्रहणं। प्रपचति देश्यादौ अर्थः प्रयोजनं यस्य तत्तथोक्तम्। नाम प्रपचति देश्यार्थम् इत्येतस्य विग्रहं व्याख्याता कृत्वा प्रदर्शयन् अस्ति। अयमभिप्रायः, अस्य अभिप्रायं प्रदर्शयति। न विस्पष्टार्थं कृतग्रहणं नाम अन्येषाम् आचार्याणां मते, अपि तु प्रपचति देश्यादौ यत्र सतिशिष्टं स्वरान्तं नास्ति तत्रापि स्वरो मा भूत् तदव्ययपूर्वपदप्रकृतिस्वरः एव यथा स्यादित्येवं सप्रयोजनमाहुः। सम्यक् इति अन्येषाम् आचार्याणां मतम् उपस्थापितवान् मूलकारः। तस्य स्पष्टता व्याख्यात्रा कृता। स्वकीयं मतम् अत्र तथा किमपि न, यैः तैः यद्यदुक्तं तत्तत् सर्वम् उपस्थाप्य अध्येतॄणां सविधे आनीय उपस्थापितं वर्तते। यथा यथं गृह्णन्तु इति अभिप्रायः। अस्तु, अत्र अधिकस्पष्टतार्थं मञ्जरीग्रन्थम् आदाय व्याख्याता अत्र प्रस्तौति। पदमञ्जरीकारः हरदत्तः इत्थं कथयति अत्र हरदत्तः इदं तु वक्तव्यं प्रपचति तरामित्यादौ तरबन्तेन समासे पश्चाद् आं भवन् प्रत्ययग्रहणपरिभाषया पचतितरस्यैव घान्तत्वात् तद एव स्यात्। तत्र को दोषः सोपसर्गस्य घान्तस्य एकपद्याभावादां प्रपचतितरां देवदत्तेत्यादावामः एकान्तरम् आमन्त्रितम् अनन्तिके इत्येष विधिर्न स्यात्। शेषनिघातश्च प्रशब्दस्य न स्यात् भिन्नपदत्वात्। तस्मात् प्रशब्दस्य आमन्तेन समासः अङ्गीकार्यो न तरबन्तेन। तत्र समासत्वात् समुदायस्य प्रातिपदिकत्वे विभक्तौ ऐकपद्यं भवति। स्वरे तु दोषप्रसङ्गात् कृतग्रहणमपि वक्तव्यम् इति भाष्ये स्थितं। भाष्यस्यापि तेन सिद्धान्तः उक्तः
प्रपचति देश्यादौ का गतिः इति न विद्मः इति तत्र एषापि पङ्क्तिः तत्र हरदत्तस्य एव वा इति द्रष्टव्यं तस्यैव स्यात् यतः तस्यैव नामग्राहं प्रकृते व्याख्यात्र विचारः कृतः वर्तते। एवं रीत्या अत्र भिन्नाः विचाराः कृताः वर्तन्ते। विचारद्वयं तु मूलकारेणैव उपस्थापितं वर्तते। मञ्जरीकारस्यापि विचारः व्याख्यात्र उपस्थापितः वर्तते। मञ्जरीकारदृष्ट्या तत्र स्वरे तु दोषप्रसङ्गात् कृतग्रहणमपि वक्तव्यम् इति भाष्ये स्थितम् इति तु भाष्यकारस्य मतमपि तेन उपस्थापितम्। इतोपि अत्र स्पष्टतयावगमाय अस्माभिः भाष्ये अपि किञ्चित् दृष्टिः यदि क्रियते इतोपि स्पष्टतरः विषयः अयं स्यात् इति अहं चिन्तयामि। अलम् एतावता विचारेण अस्मिन् सूत्रे एतावान् विशेषः एव अत्र अस्माभिः द्रष्टव्यः, अवगन्तुं च यथायथं प्रयासः कर्तव्यः। अत्र नागेशं यदि पश्यामः सः तु समुद्रे तरणमिव दीर्घसन्तरणमिव अत्र विचारं कुर्वन्नस्ति। अतः यथा कालं यथा सौकर्यं नागेशमपि अत्र पठितुं शक्नुयाम। भवतु, इदानीम् अग्रिमस्य सूत्रस्य वयम् आरम्भं कुर्मः। अग्रे सूत्रं भवति, व्याख्याता इङ्गितं करोति उभे वनस्पतिमिति। तत्र वनस्पतिमिति तु उदाहरणं प्रति इङ्गितम् अस्ति। सूत्रं वयं पश्यामः। आदौ उभे वनस्पत्यादिषु युगपत् इति भवति सूत्रं। तत्र उभे इति प्रथमा विभक्तेः द्विवचनान्तं, नित्यद्विवचनान्तः अयं शब्दः नपुंसकलिङ्गे द्विवचने इदं भवति। ततः वनस्पत्यादिषु इति सप्तमी विभक्तेः बहुवचनान्तं पदं भवति। युगपत् इति अव्ययपदं भवति। प्रकृत्या भगालम् इत्यतः प्रकृत्या इत्यनुवर्तते। ततः प्रकृते सूत्रार्थः द्रष्टव्यः। एषु पूर्वोत्तरपदे युगपत् प्रकृत्या नाम वनस्पत्यादिगणे, तत्र कथं विग्रहः, वनस्पतिः आदिः येषां ते वनस्पत्यादयः, वनस्पत्यादिगणे पठिताः सन्ति ये शब्दाः ते प्रकृत्या नाम तत्र किमुक्तम्, एषु पूर्वोत्तरपदे युगपत् प्रकृत्या नाम तत्र पूर्वपदं वा भवतु उत्तरपदं वा भवतु उभयत्रापि तत्र प्रकृतिभावः भवति इति भावः। तत्र उदाहरणानाम् अवलोकनात् पूर्वं वयं सकृत् तत्र गणपाठं पश्यामः। नाम वनस्पत्यादिगणे के शब्दाः अन्तर्भवन्ति इति चेत् वनस्पतिः, बृहस्पतिः, शचीपतिः, तनूनपात्, नराशंसः, शुनश्शेपः, षण्डामर्कौ, तृष्णावरूत्री, लम्बा विश्ववयसौ, मर्मृत्युः इति एते शब्दाः वनस्पत्यादिगणे गणपाठे दृश्यन्ते। पाठभेदः ईषद् भवितुमर्हति, तदर्थं गणपाठान्तराणि अपि द्रष्टुं शक्नुयाम। अस्तु, ततः उदाहरणानि अधुना पश्यामः। व्याख्याता कथयति वनस्पतिमिति मूले एषु तत्र उदाहरणं मन्त्रांशः दीयते खलु मूले, किं वनस्पतिं वन आ इति अस्ति खलु। तत्र विचारः कर्तव्यः वर्तते। व्याख्याता कथयति वनशब्दः नव्विषयस्यानन्तस्य, नव्विषयस्यानसन्तस्य एवं खलु, नव्विषयस्यानिसन्तस्य, अनिसन्तस्य तत्र इकारः किञ्चित् लेखनदोषकारणात् लुप्तः वर्तते। अस्तु, नव्विषयस्यानिसन्तस्य इत्याद्युदात्तः कः वनशब्दः। अग्रे पतिशब्दः, पतिशब्दोऽपि पातेर्डतिः इति डतिप्रत्ययान्तः प्रत्ययस्वरेण। सम्यक्। अतः उभौ अपि इमौ प्रकृते आद्युदात्तभूतौ स्तः, आद्युदात्तश्च इति खलु उच्यते। ततः अग्रे किमुच्यते चेत्
पारस्करादित्वात् सुट् अत्र पूर्वपदं भवति बृहत् उत्तरपदं भवति पति सुडागमः भवति तत्र बृहत् स् पति एवं खलु तत्र पारस्करप्रभृतीनि च संज्ञायाम् इति च सूत्रम् अस्माभिः पूर्वं पठितमेव वर्तते एवं खलु कथयति पारस्करादित्वात् सुट् बृहस्पतिमिति मूले उक्तं खलु नैव अहं तु उदाहरणान्तरे प्रविष्टो वा इति अत्र आदौ चर्चा अस्माभिः वनस्पति इत्येतस्य क्रियमाणमस्ति खलु क्षन्तव्यः तर्हि वनपति सुडागमः वनस्पति इति सिद्ध्यति तावदेव सम्यक् तर्हि किं प्रकृतसूत्रेण नाम समासस्य इति अन्तोदात्तत वा अथवा प्रकारान्तरेण वा अन्यः कोऽपि स्वरः अत्र यदि प्राप्तः भवति सः न भवति परन्तु उभे वनस्पत्यादिषु युगपत् इत्यत्र तत्र वन इत्यत्र वकारात् परतः यः अकारः पकारात् पति इत्यत्र पकारात् च परतः यः अकारः उभयोः स्वरयोः उदात्तभूतयोः प्रकृतिभावः भवति ततः अनुदात्तं पदमेकवृजमित्यनेन शेषनिघातः भवति नकारात् परतः विद्यमानः स्वरः अकारः अनुदात्तः भवति तकारात् परतः विद्यमानः इकारः च अनुदात्तः भवति प्रकृते च उदात्तादनुदात्तस्य स्वरितः इति न भवति कुतः नोदात्तस्वरितोदयमगार्ग्यकाश्यपकालवानाम् इति निषेधात् सम्यक् इति एतावान् विशेषः अस्मिन् उदाहरणे भवति अन्यानि अपि अत्र उदाहरणानि यानि सन्ति तानि वयं बृहस्पतिरित्यादीनि तानि अग्रिमपाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् एवञ्च तत्र समासस्वरप्रकरणस्य अस्माकं क्रमे एषः 19 पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।